श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं द्वाविंशत्यधिकशततमः सर्गः। उपस्थितं तु तं कृत्वा पुष्पकं पुष्पभूषितम् अविदूरे स्थितो रामम् इत्युवाच विभीषणः। स तु बद्धाञ्जलिपुटो विनीतो राक्षसेश्वरः अब्रवीत्वरयोपेतः किं करोमीति राघवम्। तमब्रवीन्महातेजा लक्ष्मणस्योपशृण्वत विमृश्य राघवो वाक्यम् इदं स्नेहपुरस्कृतम् कृतप्रत्यत्नकर्माणः सर्वैव वनौकसः रत्नैरथैश्च विविधैः सम्पूज्यन्तां विभीषण सहामीभिस्त्वया लङ्का निर्जित राक्षसेश्वर हृष्टैः प्राणभयं त्यक्त्वा सङ्ग्रामेष्व निवर्तिभिः। तैमे कृतकर्माणः सर्व एव वनौकसः धनरत्नप्रदानैश्च कर्मैषां सफलं कुरु। एवं सम्मानिताश्चैते नन्द्यमानाथ यथा त्वया भविष्यन्ति कृतज्ञेन निर्वृत्ता हरि उतपाः। त्यागिनं सङ्ग्रहीतारं सानुक्रोशं चितेन्द्रियं सर्वे त्वामभिगच्छन्ति ततः सम्बोधयामि ते। हीनं गतिगुणैः सर्वैरभिहन्तारमाहवे सेना त्यजति संविघ्ना नृपतिं तं नरेश्वर। एवमुक्तस्तु रामेण वानरांस्तान् विभीषणः रत्नार्थसंविभागेन सर्वानेवाभ्यपूजयत्। ततस्तान् पूजितान् दृष्ट्वा रत्नार्थैर् हरियूतपान् आरुरोह तथा रामस् तद्विमानमनुत्तमम् अङ्केनादाय वैदेहीं लज्जमाना मनस्विनीं लक्ष्मणेन सह भ्रात्रा विक्रान्तेन धनुष्मता अब्रवीत् स विमानस्थ पूजयन् सर्ववानरान् सुग्रीवं च महावीर्यं काकुत्स्थ स विभीषणम्। मित्रकार्यं कृतमिदं भवद्भिर्वानरर्षभाः अनुज्ञाता मया सर्वे यथेष्टं प्रतिगच्छत। यत्तु कार्यं वयस्येन स्निग्धेन च हितेन च कृतं सुग्रीव तत्सर्वं भवता धर्मभीरुणा। किष्किन्धां प्रति याह्याशु स्वसैन्येनाभिसंवृतः स्वराज्ये वसलङ्कायां मया दत्ते विभीषण। न त्वां दर्शयितुं शक्ता सेन्द्रापि दिवौकसा अयोध्यां प्रति यास्यामि राजधानीं पितुर्मम। अभ्यनुज्ञातुमिच्छामि सर्वानामन्त्रयामि वः। एवमुक्तास्तु रामेण हरीन्द्रहरयस्तत ऊचुः प्राञ्जलयः सर्वे राक्षसस्य विभीषणः। अयोध्यां गन्तुमिच्छामः सर्वान्नयतु नो भवान् मुद्युक्ता विचरिष्यामो वनान्युपवनानि च दृष्ट्वा स त्वामि अभिषेकार्हं कौसल्यामभिवाद्य च अचिरात् आगमिष्यामः स्वगृहान् नृपसत्तम। एवमुक्तस्तु धर्मात्मा वानरैः स विभीषणैः अब्रवीद्वानरान् रामः सुसुग्रीव विभीषणान् प्रियात् प्रियतरं लब्धं यदां सस्सुहृज्जनः सर्वैर् भवद्भिः सहितः प्रीतिं लप्स्यते पुरीं गतः। क्षिप्रभारोह सुग्रीव विमानं सह वानरैः त्वमप्यारोह मामात्यो राक्षसेन्द्र विभीषण। ततः सपुष्पकं दिव्यं सुग्रीवः सह वानरैः आरुरोह मुदा युक्तः सामात्यश्च विभीषणः। तेष्वारूढेषु सर्वेषु कौबेरं
परमासनं राघवेनाभ्यनुज्ञातम् उत्पपात विहायसम् खगतेन विमानेन हंसयुक्तेन भास्वता प्रहृष्टश्च प्रतीक्तश्च बभौ रामः कुबेरवत् ते सर्वे वानरशाश्व राक्षसाश्च महाबला यथा सुखमसंवादं दिव्ये तस्मिन्नुपाविशन् इत्याश्रये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे द्वाविंशत्यधिकशततमः सर्गः।